आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचिका सुषमा कुमारी। आदौ मुख्यवार्ताः। प्रधानमन्त्रिणा नरेन्द्र मोदिना प्रशासनिक क्षेत्रे 1,50,000 नवचितेभ्यः कार्मिकेभ्यः नियुक्तिपत्राणि आवंटितानि। भारतदेशे खरीफ शस्यावधौ 1,485 लक्ष मीट्रिक टन गोधूम उत्पादन अनुमानो वर्तते। प्रधानमन्त्री नरेन्द्र मोदी श्वः प्रातः कालावधौ 11 वादने आकाशवाणीतः मन की बात इति कार्यक्रमे स्वीय उद्गाराः प्रकटयिष्यन्ति। हमास आतंकी आक्रमणस्य कोऽपि उल्लेख नैव भूत कारणात् भारतदेशेन संयुक्त राष्ट्र महासभायां जॉर्डन प्रारूप प्रस्तावे मतदाने प्रतिभागं नैव अकरोत्। अन्तर्जालीय माध्यमेन 1,50,000 नवनियुक्त कर्मचारिभ्यः नियुक्तिपत्राणि वितरितानि। नवनियुक्तान् सम्बोधयन् प्रधानमन्त्रिणा कथितं यत् भारतं प्रत्येकस्मिन्नपि क्षेत्रे विकासशीलमस्ति, येन उद्योगस्य सृजने साहाय्यं प्राप्यते। पर्यटनम् एव क्रीडा क्षेत्रे अपि विकासस्य उल्लेखं कुर्वन् श्रीमोदिना कथितं यत् एतेषु क्षेत्रेषु अपि वृत्त्यवसराः जायमानाः सन्ति। प्रधानमन्त्रिणा प्रोक्तं यत् पारम्परिक उद्योग क्षेत्राणि दृढीकर्तुं सर्वकारः सकारात्मक पदक्षेपान् सन्धारयति। तेन कथितं यत् सर्वकारः युवकानां कल्याणार्थं पूर्ण प्रतिबद्धोऽस्ति। सर्वकारेण नियुक्ति प्रक्रियां सम्यक् कर्तुं सक्रिय पदक्षेपाः सन्धारिताः। प्रधानमन्त्रिणा प्रोक्तं यत् एससी परीक्षा 13 क्षेत्रीय भाषासु आयोजयिष्यते। अनेन भाषाकारणात् ये काठिन्यम् अनुभवन्ति ते अपि साहाय्यं प्राप्स्यन्ति। अवसरेऽस्मिन् केन्द्रीय मन्त्री जितेन्द्र सिंहः प्रोक्तवान् यत् अशेषे हि देशे अद्य वृत्तिमेलकस्य 10 संस्करणस्य आयोजनं जायमानमस्ति। अस्मिन् पर्याये भारतीय रेलवे मध्ये सर्वाधिकाः नियुक्तयः भविष्यन्ति। वृत्तिमेलकमिदं देशस्य 37 स्थानेषु आयोजितम्। एताः नवनियुक्तयः रेलमन्त्रालये, गृहमन्त्रालये, पत्रचार विभागे, राजस्व विभागे अपि च अन्येषु विभिन्नेषु विभागेषु भविष्यन्ति। प्रधानमन्त्री श्री नरेन्द्र मोदी भौमवासरे नवदिल्ल्यां कर्तव्यपथि मेरी माटी मेरा देश इति अभियानस्य समापन कार्यक्रमं सम्बोधयिष्यति। कार्यक्रमोऽयं मेरी माटी मेरा देश इति अभियानस्य अमृत कलश यात्रायां समापनस्य प्रतीको वर्तते। अत्र कार्यक्रमस्य समापन वेलायां 6,60,70 जनपदेभ्यः 7,000 खण्डेभ्यः अमृत कलश यात्री भागं गृहीष्यन्ति। कार्यक्रमः आजादी का अमृत महोत्सव इति समापन सत्रकं प्रतीको वर्तते। भारतदेशस्य स्वतन्त्रतायाः 75 वर्षपूर्त्यवसरे सोत्साहपूर्वकं मार्च 12 दिनाङ्के 1,20,2000 वर्षे शुभारम्भितम्। सोमवासरे मंगलवासरे च नवदिल्ल्यां सम्पत्स्यमाणे समारोहेऽस्मिन् संस्कृति मन्त्रालयस्य सचिवेन गोविन्द मोहनेन भणितं यत् 36 राज्येभ्यः केन्द्रशासित प्रदेशेभ्यः 17,000 अमृत कलश यात्री रविवासरे राष्ट्रिय राजधान्यां सम्प्राप्स्यन्ति। जॉर्डन प्रस्तावे शीर्षकः वर्तते नागरिकाणां सुरक्षा विधि मानवीय दायित्वानां च यथावत् सन्धारणम्। प्रस्तावे अक्टोबर 7 दिनाङ्के इस्राएल गाजा देशयोर्मध्ये संशोधन प्रस्तावः सम्प्रस्तुतः। अत्र 20 मतानि पक्षे 14 च विरोधे मतानि जातानि। अद्य रात्रौ आंशिक चन्द्रग्रहणं भविष्यति। इदं ग्रहणं सम्पूर्ण भारतदेशे दृग्गोचरो भविष्यति। ऋतुविभागेन समुदीरितं, 'यत् ग्रहणमिदं अर्धरात्रौ 5:05 वादनात्
समारभ्य 24:02 यावत् सम्प्रचलिष्यति। चन्द्रग्रहणस्य अयम् अवधिः 29:1 घण्टात्मकं भविष्यति। चन्द्रग्रहणमिदं एशिया, यूरोप, अफ्रीका, पूर्व दक्षिण अमेरिका, ऑस्ट्रेलिया समेत्य अन्येषु देशेषु अपि दृग्गोचरो भविता। कृषि कृषक कल्याण मन्त्रालयेन प्रवर्तमान आगामि वर्षाय च कृते प्रमुख खरीफ शस्यानाम् उत्पादनाय प्रथम अग्रिम अनुमानं सम्प्रसारितम्। अस्यां दिशि देशे शस्योत्पादने 1,485 लक्ष मीट्रिक टनाधिक विवर्धनस्य आशा विराजते। तण्डुलोत्पादनं 1,063 लक्ष मीट्रिक टनाधिक अनुमानः, अन्य च 24,200 लक्ष मीट्रिक टन अधिक द्विदलनं च उत्पादनं 63.31 लक्ष मीट्रिक टन स्थिरतायाः अनुमानो वर्तते। मन्त्रालयेन एतदपि प्रतिपादितं यत् विगत वर्षे अन्तिमम् अनुमानस्य तुलनायां गोधूम 2 लक्ष हेक्टेयर अनुमानो वर्तते। औसत खरीफ तण्डुलस्य उत्पादनस्य तुलनायां 1 लक्ष टन अधिक अनुमानो वर्तते। अद्य अशेषे हि देशे वाल्मीकि जयन्ती आमान्यते। वाल्मीकिः संस्कृत साहित्यस्य प्रथमो कवि वर्तते। तेन रामायण ग्रन्थस्यापि रचना विहितास्ति। अयं दिवसः प्रगति दिवसः इत्यपि कथ्यते। प्रधानमन्त्री श्री नरेन्द्र मोदी वाल्मीकि जयन्तीमालक्ष्य जनेभ्यः शुभकामनाः प्रदत्तवान्। सहैव तेन एकस्मिन् सन्देशे कथितं यत् महर्षि वाल्मीकेः विचाराः अद्यापि भारतीय समाजं प्रेरणां प्रयच्छन्ति। श्री अमित शाहः अद्य जबलपुरे शहीद शंकर शाह, रघुनाथ शाहस्य च प्रतिमायां पुष्पाञ्जलिः समर्पयिष्यति। असौ भारतीय जनता पार्टी इति दलस्य कार्यालये जबलपुरे मण्डल स्तरीय उपवेशनम् अपि सम्बोधयिष्यति। एतदनन्तरं श्री अमित शाहः हिन्दवाडायां जुन्नार देवे जनसभामेकाम् अपि सम्बोधयिष्यति। गृहमन्त्री सायंकाले भाजपा कार्यालये भोपाल नगरे नर्मदापुरम मण्डले अपि उपवेशनम् एकं सम्बोधयिष्यति। मध्यप्रदेशे विधानसभेय निर्वाचनानां कृते श्वः 670 प्रत्याशिनः 763 नामाङ्कनपत्राणि प्रपूरितानि। राज्ये साम्प्रतं यावत् 1,548 प्रपत्राणि सम्पूरितानि। राज्ये साम्प्रतं यावत् 1,548 प्रपत्राणि प्रपूरितानि। प्रपत्राणां प्रपूरण अन्तिम दिवसः अक्टोबर 30 वर्तते। सर्वेषु 230 आसनेभ्यः मतदानम् एकस्मिन्नेव चरणे 17 दिनाङ्के नवम्बर मासे भविष्यति। अथ च मतानां गणना दिसम्बर 3 दिवसे भविता। अत्रान्तरे राज्य विभिन्न दलीय वरिष्ठ नेतृभिः साकं निर्वाचन प्रचाराभियानमपि समायाति। भारतीय जनता पार्टी इति दलस्य वरिष्ठ नेता गृहमन्त्री च अमित शाहः मध्यप्रदेशीय 3 दिवसीयायाः यात्रारतो अपि वर्तते। महिला एशियाई प्रतिस्पर्धा यष्टि क्रीडायां प्रथम प्रागुपान्तचक्रे रांची झारखण्ड जापान कोरिया स्पर्धा प्रचल्यते। अत्र जापानदेश 2-0 अन्तरालेन अग्रे सरति। इति वार्ताः।